कञ्जातपत्राय च लोचनाय कर्णवतंसोज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तो रामाय सलक्षणाय विद्युन्निभाम्भोधसुविग्रहाय विद्याधरैः संस्तुतसद्गुणाय वीरावताराय विरोधिहत्रे नमोऽस्तु रामाय सलक्षणाय संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्षणाय पीताम्बरालङ्कृतमज्झकाय पितामहेन्द्रामरवन्दिताय पित्रे स्वभक्तस्य जनस्य मात्रे नमोस्तु रामाय सलक्षणाय नमो नमस्ते किल पूजिताय नमो नमस्तेन्दुनिभाननाय नमो नमस्ते रघुवंशजाय नमोऽस्तु रामाय सलक्षणाय इमानि पञ्चरत्नानि त्रिसंजं यः पटेर्नरः सर्वपापविनुर्मुक्तः सयाति परमां गतिम्